ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 30 पाठः गतपाठः प्रवृत्तः। तस्मिन् 30 पाठे वयं सर्वादौ तावत् आमि सर्वनाम्नः सुट् इति सूत्रगतं विचारं कृतवन्तः। तत्रापि नाम सर्वनाम्नः परस्य इत्येवं व्याख्यानं न क्रियते, परन्तु अवर्णान्तात् परस्य सर्वनाम्नः इत्येवं व्याख्यानं क्रियते। तादृशव्याख्याने तत्र वर्णाश्रमेतराणाम् इत्यादीनामपि सिद्धिर्जायते। सर्वविधा मर्यादा शब्दगता रक्षिता भवति, अन्वाख्यानमर्यादा। ततश्च तत्र एत्वषत्वविधानात् परम् अथवा एत्वषत्वविधानेन सर्वेषाम् इति रूपं साधितं। किञ्च सप्तमी विभक्तेः एकवचने सर्वस्मिन् ङी स्थाने स्मिन् इति आदेशे सति सर्वस्मिन् इति रूपं साधितम्। अन्यत्तु रामशब्दवत् एव भवति इति अस्माभिः तत्र पठितं। नाम अन्यानि रूपाणि। एवमेव च अन्ये ये विश्व इत्यादयः शब्दाः वर्तन्ते, अकारान्ताः सर्वनामशब्देषु, ते अपि सर्वशब्दवदेव अस्माभिः ज्ञातव्याः इति अपि तत्र पठितं। ततश्च ततः उक्तं नाम सर्वादिगणे पठिताः शब्दाः कति इति चेत् 35 भवन्ति। तेषां 35 शब्दानां पाठः मूले एव ग्रन्थकारेण कृतः। तत्र सर्वविश्व उभय डतर डतम अन्य अन्यतर इतर त्वत् तत्त्व नेम समसिम पूर्वापरावरदक्षिणोत्तरापराधराणि व्यवस्थायाम संज्ञायां स्वमज्ञादिधनाख्यायाम् अन्तरं बहिर्योगोपसंज्ञानयोः त्यद् तद् यद् एतद् इदम् अदस् एक द्वि युष्मद् अस्मद् बहु किम् इति एते 35 शब्दाः प्रकृते सर्वादिगणे पठ्यन्ते। ततश्च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थं पठिता। इति शब्दः सर्वादिगणसमाप्तिद्योतनार्थः। नाम सर्वादिगणे पठितान् शब्दान् पठित्वा, सर्वादिगणे ये शब्दाः सन्ति तान् पठित्वा ततः परम् अन्ते इति यदुक्तवान् तत्तु गणसमाप्तिं सूचयितुम् उक्तवान्। नाम एतावन्तः एव शब्दाः। ततः उक्तवान् व्याख्याता तत्र विश्वशब्दोऽपि सर्वशब्दपदेव। विश्वशब्दः यः वर्तते सोऽपि यथा सर्वशब्दस्य रूपाणि भवन्ति अथवा याः व्यवस्थाः सर्वशब्दविषये अस्माभिः दृष्टाः, सर्वनामसम्बद्धाः, सर्वनामकार्याणि यानि यानि अस्माभिः दृष्टानि तानि प्रकृते अपि तथैव भवन्ति इति उक्तम्। ततः च तत्र अग्रे कथितम् अग्रे इदानीम् उच्यमानं वर्तते। एवञ्च
अजन्तपुल्लिङ्गप्रकरणस्य अस्य तत्र 31 पाठः एषः आरब्धः भवति। 31 अस्मिन् पाठे तत्र अग्रे केचन विशेषाः उच्यमानाः वर्तन्ते। उभशब्दविषये कश्चन विशेषः उच्यमानः वर्तते। कथयति उभशब्दे तु विशेषमाः, यद्यपि उभशब्दः यः वर्तते सोऽपि तत्र अकारान्तः वर्तते। त्रिषु लिङ्गेषु उपयुज्यते, परन्तु तत्र केचन विशेषाः सन्ति, एवं खलु। तान् विशेषान् कथयति, अथवा तत्र विद्यमानं विशेषं कथयति। किं कथयति? तत्रेति। मूले पश्यन्तु, तत्र उभशब्दः द्वित्वविशिष्टस्य वाचकः इति। उभशब्दः यः वर्तते सः द्वित्वविशिष्टस्य वाचकः वर्तते, एवं खलु। नाम द्वित्वस्य अर्थः, नाम द्वयोः कयोश्चित् अर्थः उभशब्देन ज्ञायते। द्वित्वविशिष्टस्य नाम द्वित्वसहितस्य अथवा द्वित्वयुक्तस्य वाचकत्वात् नैव मूले उक्तं खलु, तत्र उभशब्दो द्वित्वविशिष्टस्य वाचकः। नाम द्वयोः कयोश्चित् अत्र ज्ञानं भवति इति पूर्वमुक्तमेव। नाम द्वयोः कथनाय उभशब्दस्य प्रयोगः भवति इति। अग्रे व्याख्याता कथयति अत एवेति। मूले पश्यन्तु, अत एव नित्यं बहुवचनान्तः। नाम द्वित्वविशिष्टस्य वाचकः एषः उभ इति शब्दः वर्तते इति कृत्वा नित्यं द्विवचनान्तः एषः भवति। कथयति अग्रे, द्वित्वविशिष्टवाचकत्वात् एव इत्यर्थः। नाम अत एव नाम द्वित्वविशिष्टवाचकत्वात् इति। द्वयोः एव कयोश्चित् कथनाय उभशब्दः प्रयुज्यते इति कृत्वा द्वित्वे एव अस्य प्रयोगः भवति इति। एवं खलु। नित्यं द्विवचनान्तः इत्युक्तम्। नित्यमिति तस्य व्याख्यानं करोति, सर्वदा द्विवचनान्तः इत्यर्थः। नित्यमर्थात् सर्वदापि तस्य द्विवचनान्तता एव भवति इति प्रकृते अर्थो ज्ञेयः। कथयति अग्रे, द्विवचनान्तः एव न तु एकवचन बहुवचने इति यावत्। नाम अस्य शब्दस्य एकवचनं वा द्विवचनं वा न भवति। तत्र एकवचनं वा बहुवचनं वा न भवति, परन्तु केवलं द्विवचनम् एव अस्य उभशब्दस्य भवति इति। कथयति तेन टावादि न निवार्यते इति। नाम अयं नित्यद्विवचनान्तः एव। एकवचनान्तः बहुवचनान्तो वा न भवति। नाम द्विवचनान्तः अस्ति चेदपि टावादिनां स्त्रीप्रत्ययानां निवृत्तिः द्विवचने न भवति इति। अर्थात् स्त्रीलिङ्गे अपि अयं शब्दः प्रयुज्यते चेत् द्विवचनान्ततया एव प्रयुज्यते। नपुंसकलिङ्गे वा उपयुज्यते चेत् द्विवचनान्ततया एव उपयुज्यते। अस्य एकवचनं नास्ति, बहुवचनं नास्ति, अतः प्रकृते स्त्रीलिङ्गे विद्यमानं रूपम् एव न भवति इति न। अपि च स्त्रीलिङ्गे विहितः यः प्रत्ययविशेषः सः न भवति इत्यपि न। तयोः अपि नाम स्त्रीलिङ्गे अपि अत्र रूपाणि भवन्ति। तानि च रूपाणि अग्रे ज्ञास्यन्ते। अस्माभिः
तत्र तत्तल्लिङ्गसम्बद्धं प्रकरणं पठनीयं वर्तते खलु। अजन्तेषु त्रिधा विभज्यते, हलन्तेषु त्रिधा विभज्यते। आदौ पुल्लिङ्गाः, ततः स्त्रीलिङ्गाः, ततः नपुंसकलिङ्गाः। उपशब्दात् टाप् प्रत्ययः भवति, ततः स्त्रीप्रत्यये ततः टाबन्तस्य स्त्रीलिङ्गे का प्रक्रिया भवति तत्सर्वम् अस्माभिः अग्रे ज्ञास्यते। नाम तेन टाबादिन निवार्यते इत्यस्य अयमेव भावः। नाम एकवचनं बहुवचनं नास्ति चेदपि केवलं द्विवचनम् एव अस्ति तर्हि अपि प्रकृते टाबादयस्तु भवन्ति एव। नाम अकारान्ततया केवले पुल्लिङ्गे एव अयं शब्दः इति तु न शङ्कनीयं, तथा तु नास्ति इति उच्यते। अग्रे कथयति, नन्वेवं सति जसः शी, कस्मिन् वचने इदं कार्यं कृतम् अस्माभिः? जसः शी, जस इत्यस्य स्थाने शी इति भवति इति इदं कार्यं कस्मिन् वचने कृतम् इति चेत् बहुवचने कृतं। सर्वनाम्नः स्मै कस्मिन् वचने कृतं? ङस्थाने स्मै इति आदेशः कस्मिन् वचने भवति इति चेत् एकवचने कृतं। चतुर्थीविभक्तेः एकवचने इदं कार्यं कृतं। जसः शी इति तु प्रथमाविभक्तेः बहुवचने कार्यं क्रियते। अग्रे पश्यन्तु, ङस्मात् स्मिनौ इदं कार्यं कस्मिन् वचने क्रियते इति चेत् एकवचने एव क्रियते। ङसि इत्यस्य स्थाने स्मात् इति आदेशः एकवचने एव भवति, यतः ङसि इति प्रत्ययः एकवचनस्थः। एवं खलु, ङि स्थानेऽस्मिन् आदेशः एकवचने भवति वा न वा? अग्रे आमि सर्वनाम्नः सुट् इति सुट् कस्मिन् वचने भवति? अयं सुट् इति बहुवचने भवति, यथा आम् प्रत्ययः बहुवचने अस्ति, अतः बहुवचने एव सुट् भवति। कथयति, इत्युक्तानां सर्वनामकार्याणाम्, एतानि सर्वाणि अपि सर्वनामकार्याणि वर्तन्ते, यानि अस्माभिः एभिः सूत्रैः परिगणितानि। कानि? जसः शी, सर्वनाम्नः स्मै, ङस्मात् स्मिनौ, आमि सर्वनाम्नः सुट्, इमानि सर्वाणि अपि वा न वा? तर्हि इमानि कार्याणि सर्वाणि अपि अवधानेन पश्यन्तु। द्विवचनस्थं कार्यं यत्किमपि नास्ति। जसः शी एकवचने भवति वा? जसः शी द्विवचने भवति वा? न, बहुवचने भवति। सर्वनाम्नः स्मै द्विवचने भवति वा? न, एकवचने एव भवति। ङस्मात् स्मिनौ किं द्विवचने भवति वा? न, केवले एकवचने एव भवति। आमि सर्वनाम्नः सुट् किं द्विवचने भवति वा? न, बहुवचनस्य अयं विषयः। यथा आम् इति बहुवचने एव भवति, अतः बहुवचनस्थस्य आमः एव तत्र सुडागमः इत्युच्यते। येषु एकमपि कार्यं तत्र द्विवचनस्थं नास्ति। तदेव कथयति, इत्युक्तानां सर्वनामकार्याणां द्विवचने अभावात्। नाम एतानि यानि कार्याणि एतावता उक्तानि अस्माभिः पठितानि, विशिष्य सर्वनामशब्दान् आदाय यानि भवन्ति, तेषाम् येषां कार्याणां द्विवचने अभावात्, नाम द्विवचने प्रवृत्तिः न भवति। क्वचित् बहुवचने एव, क्वचित् एकवचने एव। द्विवचने अभावात् उभशब्दस्य, उभ इति यः शब्दः वर्तते तस्य सर्वादिगणे पाठः व्यर्थः इत्यत आह। नाम सर्वादिगणे यः पाठः कृतः वर्तते उभशब्दस्य, तस्य पाठः व्यर्थः। यतः सर्वादिगणे कस्यचित् पाठः क्रियते, किमर्थः सः पाठः क्रियते? एवं खलु प्रश्नः उत्तिष्ठति। इति चेत् सर्वनाम संज्ञा तस्य शब्दस्य भवतु इति एतदर्थं तत्र पाठः क्रियते कस्यचित् शब्दस्य। सर्वनामसंज्ञा च तस्य तत्तत् शब्दस्य कुतः अपेक्षिता भवति इति चेत् तत्र सर्वनामसम्बन्धीनि कार्याणि तत्र कर्तव्यानि भवन्ति।
जसहसि नसिंहस्मात् स्मिनौ आमे सर्वनाम्नः सुट् सर्वनाम्नस्मै इत्यादीनि कार्याणि। एतदर्थं तत्र शब्दानां पाठः क्रियते। इदानीम् उभशब्दः तदेव कथयन् अस्ति। नाम इत्युक्तानां नाम इमानि यानि कार्याणि उक्तानि सर्वनामकार्याणां द्विवचने अभावात् नाम यानि कान्यापि सर्वनामकार्याणि अस्माभिः एतावता पठितानि तानि द्विवचने नाम द्विवचने तु न श्रूयन्ते उभशब्दस्य, एवं खलु। द्विवचने अभावात् उभशब्दस्य सर्वादिगणे पाठः व्यर्थः। उभशब्दस्तु नित्यद्विवचनान्तः एव भवति, तस्य तु एकवचनं न भवति, बहुवचनमपि च न भवति, एवं किल। तर्हि तस्य एकवचनमेव नास्ति, बहुवचनमेव च अपि यदि नास्ति, तर्हि अपि च द्विवचने सर्वनामसम्बद्धं कार्यमपि किमपि नास्ति, तर्हि किं प्रयोजनं। सर्वनामसंज्ञार्थम् अस्य उभ इति शब्दस्य गणे प्रवेशेन किं प्रयोजनं। सः उभशब्दः गणे प्रवेशनीयः, गणे पठनीयः, गणे पठित्वा ततः परं तस्य सर्वनामसंज्ञा वक्तव्या इत्यादि वचनस्य प्रयोजनमेव न खलु वर्तते। परन्तु अत एव तस्य अग्रे समाधानम् अस्ति कथयन् ग्रन्थकारः इति। किं समाधानं कथयति इति चेत् तत् पश्यन्तु। तस्येहेति मूले उक्तं तस्य इह पाठस्थो उभकौ इति अकजर्थः इति कथयति। पंक्तिं व्याख्याता कथयति तस्य कथयति उभशब्दस्य अर्थात् तस्य अर्थात् उभशब्दस्य इत्यर्थः। इह अर्थात् सर्वादिगणे पाठस्थो उभकौ इति इत्यत्र नाम उभकौ इत्यस्मिन् प्रयोगे अव्ययसर्वनाम्नाम् अकच प्राक्टेः इति अकच प्रत्ययार्थः इत्यर्थः, एवं खलु। नाम उभकौ इति रूपं साधनीयं, तच्च अकचि सति सेत्स्यति। अकच्च कदा भविष्यति, यदा उभशब्दस्य तत्र सर्वनामसंज्ञा भविष्यति, एवं खलु। यतः अव्ययानाम् अपि च सर्वनामशब्दानाम् अकच उच्यते, अकच इति प्रत्ययः उच्यते, टेः प्राक् भवति इत्यपि तत्र उच्यते, एवं खलु। तर्हि उभशब्दः अव्ययं तु नास्ति, तस्य अव्ययत्वं तु नास्ति, तर्हि तस्य अकच यदि वक्तव्यः तस्मिन् टिभागः कः, भकारोत्तरवर्ती अकारः। तस्मात् पूर्वं यदि अकच वक्तव्यः तर्हि सः अकच तदा एव अत्र भवितुम् अर्हति यदा उभ इति शब्दस्य सर्वनामसंज्ञा स्यात्। अव्ययसर्वनाम्नाम् अकच प्राक्टेः इत्यस्मिन् सूत्रे सर्वनाम्नाम् अकच भवति इत्युक्तम्। एवञ्च अकच प्रत्ययः यदि कर्तव्यः तर्हि उभशब्दस्य सर्वनामसंज्ञा वक्तव्या। सर्वनामसंज्ञा यदि वक्तव्या तर्हि उभशब्दः सर्वादिगणे पठनीयः, अत एव सर्वादिगणे उभशब्दः पठितः। उभशब्दे टिभागः कः, अ, उभ अ। अस्मात् अ इति टिभागात् पूर्वं खलु अकच भवति, अकचः अक् अवशिष्यते, उभ अक् अ उभका, ततः औ इति प्रत्ययः भवति द्विवचनस्थः, उभकौ इति रूपं सिद्धं भवति। सम्यक् इति समाधानम्। तत्र
एतदर्थं विचिन्त्य उभ इति शब्दस्य सर्वादिषु पाठः कृतः वर्तते। इदं प्रयोजनं वर्तते। परन्तु अत्र केचन सन्ति पूर्वपक्षाः, तेषां च तत्र निरासः। पूर्वपक्षः उपस्थाप्यते, तत्र च उच्यते। किमुच्यते पश्यन्तु। व्याख्यात्र अग्रे यद्यपि मूले अपि वक्ष्यते, परन्तु मूलं प्रति प्रापयन्नस्ति अस्मान् व्याख्याता। किं कथयति? ननु मास्तु उभशब्दस्य सर्वादिगणे पाठः इति पूर्वपक्षिणा उच्यमानं वर्तते। सर्वादिगणे पाठः मास्तु। मास्तु च सर्वनामतः, नाम तस्य सर्वनामसंज्ञा अपि मास्तु। एवं खलु। मास्तु च तत्प्रयुक्तः अकच। यदि सर्वनामसंज्ञा एव नास्ति तर्हि अकच अपि भविष्यति वा? न खलु। अकच यदि कर्तव्यः अत्र, तर्हि सर्वनामसंज्ञा अपेक्षिता। सर्वनामसंज्ञा यदि अपेक्षिता तर्हि तस्य सर्वादिगणे पाठः अपेक्षितः। परन्तु पूर्वपक्षी तु कथयन्नस्ति, सर्वादिगणे अस्य शब्दस्य पाठोऽपि मास्तु, अस्य सर्वनामसंज्ञा अपि मास्तु। अपि च सर्वनामसंज्ञाम् आश्रित्य प्रवर्तते यः अकच, सः अकजपि अत्र मास्तु। एवं खलु। तर्हि कथम् उभकौ इति रूपसिद्धिः जायेत इति अस्माकं बुद्धौ स्यात् प्रश्नः। तत्रैव कथयति सः पूर्वपक्षी। पश्यन्तु अग्रे। उभशब्दात् स्वार्थिके कप्रत्यये सत्यपि। उभशब्दात् स्वार्थिकः एषः क इति प्रत्ययः यदि उच्यते, कप्रत्ययः स्वार्थे भवति। नाम येषु येषु अर्थेषु अयम् अकच विधीयते, तेषु तेषु अर्थेषु अयं कप्रत्ययोऽपि विधीयते। स्वार्थे, कुत्सायाम्, अज्ञातादिषु अकच विधीयते। एवमेव अयं कप्रत्ययः अपि विधीयते तेषु तेषु अर्थेषु। कथयति? उभशब्दात् स्वार्थिके कप्रत्यये सत्यपि उभकौ इति रूपसिद्धेः। उभशब्दः स्वीक्रियताम्, तस्मात् क इति प्रत्ययः स्वार्थे विधीयताम्। उभक, ततः द्विवचने औ इति प्रत्यये सति उभकौ इति रूपं सेत्स्यति खलु, वा न वा? तत्र यद्यपि अगच् रहितानि रूपाणि पुल्लिङ्गे तु कानि कानि भवन्ति? उभौ, उभौ, उभाभ्याम्, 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 उभयोः, उभयोः। एवं खलु। अकच प्रत्ययः अपि अपेक्षितः, अतः सर्वादिगणे पाठः कर्तव्यः तेन। उभकौ, उभकौ, उभकाभ्याम्, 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 उभकयोः, उभकयोः। इत्यादीनि रूपाणि अपि अपेक्षितानि, तानि च अकचा लप्स्यन्ते इति एतदर्थम् उभशब्दस्य पाठः सर्वादिगणे कर्तव्यः अपेक्षा नास्ति। एतादृशं कार्यं कर्तुम् अपेक्षा एव नास्ति। कुतः? कप्रत्ययः विधीयताम्। उभशब्दात् स्वार्थिकः क इति प्रत्ययः विधीयताम्। सः केन विधीयते, कथं विधीयते इति सर्वम् अग्रे आगमिष्यति, अग्रे पठिष्यामः तद्धितेषु। यथा अकचि सति उभकौ इति रूपं सिद्धं भवति, तद्वत् कप्रत्यये सत्यपि उभकौ इति रूपं सिद्धं भवत्येव खलु, लभ्यते एव खलु। अतः किमर्थः उभशब्दः सर्वादिगणे पठनीय एव, अपेक्षा नास्ति खलु। एवं खलु। अग्रे कथयति, न च काकचोः स्वरभेदशङ्क्यः इति। कश्च अकच्च, काकचौ
तयोः काकचोः स्वरभेदः न शङ्क्यः। अकच् चित् वर्तते, कप्रत्ययः तु चित् नास्ति। अकचि सति चिदाश्रितः स्वरः तत्र प्रवर्तते, चिति। सः कप्रत्यये सति न प्रवर्तेत इति एतादृशी शङ्का न कर्तव्या। नाम पूर्वपक्षी स्वकीयम् अभिमतं, स्वकीयं मतम् इतोपि दृढीकुर्वन् कथयन्नस्ति। नाम अकच् चित् वर्तते, चितम् अकचम् आश्रित्य अथवा चितम् एतं प्रत्ययम् आश्रित्य चित्स्वरः, अग्रे स्वरप्रकरणे चितं निमित्तीकृत्य केचन स्वराः विधीयन्ते, ते तत्र पठिष्यन्ते। सः अकचि सत्येव प्रवर्तेत, कप्रत्यये सति न प्रवर्तेत, अतः अकच् कर्तव्यः एव। कप्रत्ययेन अभीष्टस्वरः न लभ्यते, यश्च अकचि सत्येव लभ्यते। अतः तदर्थं सर्वादिगणे अस्य शब्दस्य पाठः कर्तव्यः एव इति एतादृशी शङ्का न कर्तव्या। काकचोः स्वरभेद एव नास्ति। अकचि सति यः स्वरः लभ्यते अत्र, सः स्वरः कप्रत्यये सत्यपि प्राप्येत। तमेव विषयं दृढीकुर्वन् कथयन्नस्ति पूर्वपक्षी। अग्रे वदति च, तद्धितस्य इति प्रत्ययस्वरेण वा चितः सप्रकृतेः इति चित्स्वरेण वा अन्तोदात्तत्वे विशेषाभावात्। तद्धितः कप्रत्ययः क्रियते यदि, तर्हि तद्धितस्य इत्यनेन सूत्रेण तत्र तद्धितप्रत्ययं निमित्तीकृत्य यः स्वरः सः लभ्यते एव। कः? अन्तोदात्तः। चितः सप्रकृतेः इत्यादिना च चित्स्वरेण अपि अन्तोदात्तत्वमेव लभ्यते। नाम चित्वादपि अन्तोदात्तस्वरः लभ्यते, नाम उभयथापि अत्र अन्तोदात्तत्वमेव अपेक्षितम् उभकशब्दस्य। तच्च अन्तोदात्तत्वम् उभयथापि लभ्यते। कप्रत्ययं कुर्मः तर्हि अपि लभ्यते, अकचं कुर्मः तदापि लभ्यते। अतः विशेषो नास्ति। एवं खलु? तद्धितस्य चितः सप्रकृतेः इत्यादि स्वरविधानानि च अस्माभिः स्वरप्रकरणे अग्रे ज्ञास्यन्ते। प्रकृते तु पूर्वपक्षस्य उपरि ये आक्षेपाः सम्भवन्ति तेषाम् आक्षेपाणां निराकरणं व्याख्याता पूर्वपक्षी अतीव चातुर्येण कुर्वन् अस्ति व्याख्यायाम्। एवं खलु? नाम अभीष्ट अन्तोदात्तत्वविधानाय चित्स्वरः एव अपेक्षितः इति नास्ति। तत्तु कप्रत्ययेनापि, कप्रत्ययः स्वार्थे कप्रत्ययः यः विधीयते सोऽपि तद्धितप्रत्ययः एव। यथा अकच्, भेदः एषः अकच् टेः प्राग् भवति, कप्रत्ययस्तु टेः पश्चात् भवति। एवं खलु? अतः स्वरेपि विशेषो नास्ति। कप्रत्ययः क्रियताम्, अकच् प्रत्ययो वा क्रियताम्, अभीष्टस्वरः उभयथापि अत्र लभ्यते एव इति। तदेव तत्र प्रमाणमपि कथयति अग्रे। किम् उक्तं च भाष्ये, काकचोः को विशेषः, का अपि च अकच् इत्यनयोः मध्ये कः विशेषः इति। अर्थात् विशेषः नास्ति। उभयोः विधाने सति तत्र अभीष्टस्वरः अन्तोदात्तत्वेन लभ्यते एव इति। अतः कप्रत्यये, नाम अभिप्रायः कः, कप्रत्यये सत्यपि तत्र उभगौ इति इष्टरूपसिद्धिः लभ्यते एव खलु। अकच् कुतः कर्तव्यः नापेक्षिता। तत्र अकचः अपेक्षा एव नास्ति। अपेक्षा एव नास्ति तर्हि सर्वनामसंज्ञा अपि उभशब्दस्य न कर्तव्या, सर्वनामसंज्ञा अपि उभशब्दस्य न कर्तव्या। यदि तर्हि उभशब्दस्य पाठः सर्वादिगणे न कर्तव्यः, निष्प्रयोजनः तस्य पाठः अत्र।
तत्राह नाम एतादृशे पूर्वपक्षे उपस्थिते कथयति। तथा नास्ति भोः, अतीव विचिन्त्य सूत्रकारेण अस्य पाठः सर्वादिगणे कृतः वर्तते। भवता स्वपक्षात् विविधानि समाधानानि तत्र प्रदत्तानि, अङ्गीकुर्मः, सत्यं। परन्तु तत्र अस्ति कश्चन विशेषः, तदेव तत्राह किमाह न चेति मूले पश्यन्तु, न च कप्रत्ययेन इष्टसिद्धिः। कथयति अग्रे, तस्य व्याख्यां करोति, नाम कप्रत्ययेन उभकौ इति इष्टरूपसिद्धिः न च इत्यन्वयः इति सम्बन्धः। नाम तत्र प्रसङ्गे एवं समन्वयः तत्र कर्तव्यः। उभकौ इति इष्टसिद्धिः कप्रत्ययेन एव न मन्तव्या इति। कुत इत्यत आह नाम कुतः एवं द्विवचनेनेति समाधानं वर्तते। द्विवचनपरत्वाभावेन मूले पङ्क्तिं पश्यन् सामान्यतया, ततः तस्याः पङ्क्तेः समन्वयनं व्याख्यां गृहीत्वा करिष्यामः। किं कथयति? द्विवचनपरत्वाभावेन उभयतः उभयत्र इत्यादौ इव अयच प्रसङ्गात्। नाम यथा द्विवचनपरकत्वाभावे सति उभयतः उभयत्र तत्र उभशब्दात् तस् प्रत्ययः भवति, उभयत्र इत्यत्र उभशब्दात् त्रल् प्रत्ययः भवति। तत्र तसि त्रलि च परतः उभशब्दात् अयच प्रत्ययः जायते। अयचः अय इति भवति, यः च य इति रूपेण श्रूयते। उभयतः उभयत्र एवं रीत्या स च अयच द्विवचनपरकत्वाभावे एव भवति। द्विवचनं यदा परतः न भवति तदा अयम् अयच उभशब्दात् भवति। तद्वत् प्रकृते अपि अयच स्यात्। एवं खलु? नाम उभ क, यदि स्वार्थे कप्रत्ययः कृतः तर्हि उभ क इत्यवस्थायाम् उभशब्दादपि अयच स्यात्। ततः उभयकौ, एवं खलु? क परतः वर्तते तर्हि अयच आगमिष्यति मध्ये। तेन तद् उभ अय उभय क उभयक औ उभयकौ इति रूपम् अपि लब्धं भविष्यति, तन्नापेक्षितम्। अतः तादृशस्य रूपस्य वारणाय प्रकृते कप्रत्ययः न, अकजेव वक्तव्यः। सति तु अकचि अयच न भवति। कुतः न भवति तदा अस्माभिः ज्ञातव्यं वर्तते। व्याख्याक्रमानुसारं गच्छामः, पश्यन्तु किं कथयति। द्विवचने इति कथयति अग्रे, द्विवचनपरत्वाभावे उभशब्दात् अयच विहितः। नाम द्विवचनं किं भवति? औ अथवा औट् अथवा भ्याम् अथवा ओस्, एतत् द्विवचनम् इत्युच्यते। अन्यत्रापि द्विवचनसंज्ञा भवति, यथा तिप्तझि इति एतेषु तस् थस् वस् आताम् आथां वहि एतेषां द्विवचनसंज्ञा वर्तते। परन्तु प्रकृते सुपां सन्दर्भे तु औ औट् भ्याम् ओस् एतेषामेव द्विवचनम् इति संज्ञा भवति। तर्हि तादृशं द्विवचनं यदा परतः न भवति, द्विवचनपरत्वाभावे इति वदन्नस्ति,
उभशब्दात् अयच् विहितः, नाम उभशब्दः यः वर्तते तस्मात् अयचः विधानं क्रियते। एवं खलु। कथयति अकचितु सति तन्मध्यपतितस्तद्ग्रहणेन गृह्यते इति न्यायेन उभशब्देन उभकशब्दोऽपि गृह्यते। एवं खलु। एकः न्यायः तन्मध्यपतितस्तद्ग्रहणेन गृह्यते। यथा उभशब्दस्य मध्ये अकच भवति, यदि अकच कर्तव्यः भवति। एवं खलु। यतः सः टेः पूर्वं भवति। अकच यदि टेः पूर्वं भवति तर्हि तत्र उभशब्दः एव सः इति परिगण्यते। तन्मध्यपतितस्तद्ग्रहणेन गृह्यते, नाम उभशब्दस्य मध्ये पतितः यः कः अकच्, सः अकच् तद्ग्रहणेन गृह्यते, नाम उभशब्दत्वेन एव गृह्यते। यद्यपि उभक इति शब्दत्वेन तस्य श्रवणं भविष्यति, परन्तु उभशब्दस्य यदस्तित्वं तदेव तस्यापि भवति। पृथक्तया नाम अकच् तस्मात् बहिर्भूतः इति नास्ति। उभशब्दस्य अन्तः एव अकच् अपि वर्तते इति। तदेव उक्तम्, उभशब्देन उभकशब्दोऽपि गृह्यते। उभशब्देन एव उभकशब्दस्यापि ग्रहणं भविष्यति। अकच् युक्तः उभकशब्दः उभशब्दात् पृथक् नास्ति, उभशब्द एव इत्येव चिन्तनीयम्। आम्, अकचः श्रवणं तत्र भवति, तत्सत्यम्। कप्रत्यये तु तथा नास्ति। कप्रत्ययं यदि कुर्मः तर्हि उभशब्दात् अनन्तरं कप्रत्ययः भवति। अकच् तु उभशब्दस्य मध्ये वर्तते खलु। अतः अकच् सहितः अयम् उभक इति शब्दः उभशब्द एव वस्तुतः। अकचः परं तत्र अक इति श्रवणं भवति, परन्तु अस्ति सः उभशब्दः एव। उभशब्दस्य यः धर्मः, सः धर्मः एव अकचसहितस्य उभकशब्दस्य वर्तते। एवं खलु। कप्रत्ययं यदि कुर्मः तर्हि तु भिन्नः अस्ति विषयः। तर्हि तु उभशब्दः आदौ, तदनन्तरं कशब्दः। अकचं यदि कुर्मः तर्हि उभशब्दस्य मध्ये अकच वर्तते। यद्यपि उभयथापि उभक उभक इत्येवमेव श्रवणं भवति। कप्रत्ययं कुर्मः तदापि उभक इत्येव श्रूयते, अकचं कुर्मः यदि तदापि उभक इत्येव श्रूयते। तथापि तन्मध्यपतितन्यायेन तन्मध्यपतितस्तद्ग्रहणेन गृह्यते। उभशब्दस्य मध्ये अकच पतितः नाम विहितः वर्तते, अतः उभशब्दस्य ग्रहणेन एव तस्य ग्रहणं भवति। तत्र उभ पृथक् वर्तते, क पृथक् वर्तते इति नास्ति। उभशब्दस्य मध्ये अकच वर्तते इत्यस्ति। एवं खलु। कथयति तस्य च उभक औ इत्यस्यां दशायां, नाम अकच यस्मिन् पक्षे, नाम यदि अकचं कुर्मः वयं तर्हि उभक औ इत्यस्यां दशायां तस्य तस्य कस्य अकचः। कथयति तस्य च उभक औ इत्यस्यां दशायां द्विवचनपरत्वात् अयच् प्रत्ययो न भवति। द्विवचनान्तः, नित्यद्विवचनान्तः उभशब्दः। एवं खलु। तर्हि अकच विहितः यदि, तर्हि सः उभकशब्दः उभशब्द एव। एवं किल। अकचः परं तत्र अक इति एतावान् भागः अतिरिक्तः श्रूयते, तावदेव अस्ति सः उभशब्दः एव, नाम उभशब्दस्य मध्ये एव सः वर्तते। कथयति द्विवचनपरत्वात् अच प्रत्ययो न भवति, नाम तस्मात् औ इति प्रत्ययः यदा परतः भवति
तदा अयच् प्रत्ययः अचन अयच् प्रत्ययः न भवति इति। कुतः? द्विवचनं परतः वर्तते। एकः नियमः अस्ति, द्विवचनस्थः प्रत्ययः यदा परतः भवति तदा उभशब्दात् अयच् प्रत्ययः न भवति। तं नियमं वयम् अत्रैव अग्रे पठिष्यामः। मूले एव सः नियमः अग्रे वक्ष्यते। एवं खलु? यतोहि द्विवचने परतः अपि अयच् यदि स्यात् तत् अनिष्टं रूपम् अस्ति। उभक अय औ उभक अय इत्यत्र पररूपम् उभकय औ उभकयौ इति अनिष्टं रूपम् अस्ति, तन्नापेक्षितम्। एवं खलु? अतः द्विवचनं परतः लभ्यते इति कृत्वा प्रकृते उभकशब्दात् अयच् प्रत्ययः भवितुं नार्हति। एवं किल? कथयति कप्रत्यये तु सति, यदि कप्रत्ययं कुर्मः तर्हि तु तस्य उभशब्दात् परतः विहितत्वेन, सः कप्रत्ययः तु उभशब्दात् परतः विधीयते, तस्य मध्ये नास्ति। सः यथा अकच् टेः पूर्वं भवति तस्य मध्ये आगत्य तिष्ठति, तद्वत् कप्रत्ययः न तिष्ठति, यतः तस्य विषये तादृशः नियमः नास्ति। अकचः विषये एव अयं नियमः अस्ति यत् सः टेः पूर्वम् आगत्य तिष्ठति। एवं खलु? अतः उभशब्दात् परतः विहितत्वेन, नाम उभशब्दात् परतः विधीयते कः? कप्रत्ययः। तत्र उच्यते तन्मध्यपतितन्याया प्रवृत्त्या, तन्मध्यपतितस्तद्ग्रहणेन गृह्यते इति न्यायस्य तर्हि तत्र प्रवृत्तिः न भवति। कुतः? यतः कप्रत्ययः उभशब्दस्य मध्ये न विहितः वर्तते, सः तु उभशब्दानन्तरं विहितः वर्तते। यदि उभशब्दस्य मध्ये एव कप्रत्ययः अपि विहितः अभविष्यत् यथा अकच्, तदा तु उभशब्देन एव उभकशब्दस्यापि ग्रहणं भवति स्म। परन्तु तथा नास्ति, यतः सः तु परतः विहितः वर्तते, सः तस्य मध्ये टेः पूर्वं न विहितः वर्तते कप्रत्ययः अथवा विधीयते। एवं खलु? कथयति उभकशब्दस्य उभशब्देन ग्रहणाभावात्, उभकशब्दः यः वर्तते सः उभशब्देन न गृहीष्यते। उभकशब्दः तर्हि पृथक्, उभशब्दः पृथक्। अकचि तथा न, अकचि तु तस्य मध्ये एव भवति इति कृत्वा तन्मध्यपतितस्तद्ग्रहणेन गृह्यते इति न्यायेन अकच् सहितः अपि उभशब्दः एव सः, यतः तस्य मध्ये अकच् वर्तते। एवं खलु? कथयति उभशब्दस्य उभशब्देन ग्रहणाभावात्, नाम उभकशब्दः उभशब्देन न गृहीष्यते। कदा? कप्रत्ययपक्षे इदं चिन्त्यमानमस्ति, तदपि स्मरन्तु। कथयति उभशब्दस्य कप्रत्ययव्यवधानेन, इदानीं द्विवचनस्था विभक्तिः आगच्छति परतः, उभक कप्रत्ययपक्षे उभक औ, तत्र कथयति उभशब्दस्य कप्रत्ययव्यवधानेन, उभशब्दः यः वर्तते तस्य, अपि च औ इति द्विवचनस्था विभक्तिः या कृता वर्तते, तयोः मध्ये कप्रत्ययेन व्यवधानं क्रियते। यथा आदौ उभशब्दः वर्तते, अनन्तरं कप्रत्ययः वर्तते, तदनन्तरम् औ इति द्विवचनस्था विभक्तिः वर्तते अथवा द्विवचनं वर्तते। कथयति द्विवचनपरकत्वाभावात्, द्विवचनपरकत्वं नास्ति कस्य? उभशब्दस्य। मध्ये तु कप्रत्ययः वर्तते। अयचि, तर्हि अयच् भवति, उभशब्दात् अयच् भवति। का स्थितिः भविष्यति? उभ अय का औ, अयचः अय अवशिष्यते, पररूपं भविष्यति उभय का औ, उभयक औ मेलनेन उभयकौ इति रूपं स्यात्। अपेक्षितस्तु उभकौ इत्येव, उभयकौ इति प्रयोगः नापेक्षितः। एवं खलु? तर्हि कप्रत्ययपक्षे
एषा अनिष्टता उत्पद्यते। सम्यक्। तत्र प्रतिपादयति च, नाम कथं, यथा उभयतः उभयत्र इत्यत्र द्विवचनपरकत्वाभावात्, नाम द्विवचनं परतः न भवति इति कृत्वा अयच् प्रत्ययः अस्ति तद्वत् इत्यर्थः। एवं खलु। उभशब्दात् तसिल् प्रत्ययः, तस्य तस् अवशिष्यते, उभतस्। उभशब्दात् त्रल् प्रत्ययः, तस्य त्र अवशिष्यते, उभत्र। तदनन्तरं तत्र अयच् प्रत्ययः भवति उभशब्दात्, उभादुदात्तो नित्यम् इति एकं सूत्रं तेन। उभ अय तस्, उभ अय त्रल्, उभयत्रापि वदन् अस्मि, पररूपं भवति उभय तस्, उभय त्रल्, एवं उभयत्र, एवं खलु। मेलनेन उभयतः उभयत्र इति रूपं सिद्धं भवति। तर्हि तत्रापि पश्यन्तु, उभशब्दात् अयच् प्रत्ययः प्रत्ययस्य सम्भवः जातः कुतः? यतः अग्रे द्विवचनं नास्ति, अग्रे तु तत्र कः वर्तते? तस् इति प्रत्ययः वर्तते, त्रल् इति च वर्तते, अर्थात् द्विवचनं परतः नास्ति, अतः अयच् तत्र प्रवृत्तः। एवं खलु। एवमेव यदि प्रकृतेऽपि अकचं न कुर्मः, कप्रत्ययं कुर्मः, तर्हि सः क इति प्रत्ययः द्विवचनं नास्ति खलु, द्विवचनभिन्नः सः प्रत्ययः वर्तते। अतः उभशब्दस्य द्विवचनपरकत्वाभावे अयच् स्यात्। तेन उभय क उभयक औ उभयकौ इति रूपम् अनिष्टं स्यात्। अपेक्षितं तु किम्? उभकौ इत्येव। तदैव च मूले उक्तं किं? न च कप्रत्ययेन इष्टसिद्धिः द्विवचनपरत्वाभावेन उभयतः उभयत्र इत्यादौ इव अयच् प्रसङ्गात् इत्युक्तम्। एवं खलु। तद्वत् अत्रापि स्यात् इति। यदि तु अकच् क्रियते तदा एषा समस्या नास्ति, यतः उभशब्दस्य मध्ये भवति अकच्। मध्ये चेत् सः भवति, तर्हि तन्मध्ये पतितस्तद्ग्रहणेन गृह्यते इति न्यायः तत्र उपतिष्ठते। एवं खलु। नाम अकच् यदि उभशब्दस्य मध्ये पतितः तर्हि उभशब्देनैव तस्य अस्तित्वं भवति। तत्र उभ इति पृथक्, क इति पृथक् इति नास्ति, सः उभशब्दः एव। तस्य मध्ये सः विहितः, सः भिन्नः विषयः। तदनन्तरम् उभक् इति श्रूयते, सः भिन्नः विषयः। कप्रत्यये सति तु उभ इति पृथक्, क इति पृथक्। अयचि सति तु अकचि सति तु सः उभक् शब्दः अपि उभशब्दः एव। तत्र उभ इति पृथक् नास्ति, क इति पृथक् नास्ति। कुतः? अकच् तस्य मध्ये वर्तते। अतः तादृश अकच युक्तात् परतः यदा द्विवचनस्थः प्रत्ययः भवति तदा तत्र अयच् न सम्भवति। अयचः अभावः अत्र अपेक्षितः अस्ति द्विवचने परकत्वे, येन उभकौ इत्येव रूपं लभ्येत, उभयकौ इति न लभ्येत। उभयकौ तु इति प्रयोगस्तु अनिष्टप्रयोगः, यश्च कप्रत्यये सति लप्स्यते। अतः उभयकौ इत्यादीनि अनिष्टानि रूपाणि न भवेयुः। तदर्थं तत्र कप्रत्ययः निवारणीयः, अकचेव विधातव्यः। अकजेव विधातव्यः इति कृत्वा अस्य उभशब्दस्य पाठः
सर्वादिगणे कर्तव्यः। सर्वादिगणे यदा पाठः करिष्यते तदा अस्य सर्वनामसंज्ञा भविष्यति। सर्वनामसंज्ञा यदि भविष्यति तदा अव्ययसर्वनाम्नाम् अकच प्राक्टेः इत्यनेन अकचः प्रवृत्तिः भविष्यति। तस्मात् तन्मध्यवर्ति तद्ग्रहणेन गृह्यते इति न्यायाश्रयणेन प्रकृते अकचसहितः उभकशब्दः उभ एव। तस्मात् साक्षात् द्विवचनपरकत्वे सति अयच न भविष्यति। तस्मात् उभकौ इत्येव रूपम् अस्माकं सविधे लप्स्यते। उभयकौ इति अनिष्टं न लप्स्यते। समीचीनम्। इति आशयः वर्तते मूले उक्तायाः न च कप्रत्ययेन इष्टसिद्धिः द्विवचनपरत्वाभावेन उभयतः उभयत्र इत्यादौ इव अयच परसंगात् इत्यस्याः पंक्तेः। तत्र यथा अयच प्रवर्तते तद्वत् अत्रापि अयच स्यात् द्विवचनपरकत्वाभावे सति। एवं खलु। एतावान् विषयः यदि श्रुतः सम्यक्तया धृतः तर्हि अग्रिमः विषयः अवगतः भविष्यति। अग्रिमा पंक्तिः या मूले वर्तते तस्याः अवगमनम् अपि भविष्यति। सम्यक्। तत्र कथयति तदुक्तं तत्तु मूले कथयति परन्तु ततः पूर्वं व्याख्याता कथयति। द्विवचने सति नाम द्विवचनं यदा परतः भवति तदा अयच प्रत्ययः न इत्यत्र किं प्रमाणम् इति शङ्का जायते खलु। तादृशः नियमः अस्ति वा कोऽपि वा न वा। द्विवचने सति नाम द्विवचनं यदा परतः भवति तदा उभशब्दात् अयच प्रत्ययः न भवितुम् अर्हति इति यद्भवता अधुना उक्तं तदर्थं तत्र अकच कर्तव्यः कप्रत्ययः न कर्तव्यः। तादृशनियमे प्रमाणं किम् अस्ति नाम द्विवचने सति अयच प्रत्ययो न भवति इति किं प्रमाणम् इत्यत आह। अतः कथयति प्रमाणमपि दर्शयति। नाम द्विवचने सति अयच प्रत्ययः न भवति इत्यत्र प्रमाणम् अस्ति भोः तत्प्रमाणं शृणोतु इत्यत आह तदुक्तं। मूले पश्यन्तु तदुक्तं नाम उक्तं नाम एषः नियमः कृतः वर्तते उक्तः वर्तते एषः नियमः। अग्रे तत्र किं योजनीयं तद् व्याख्याता कथयति वार्तिककृतेति शेषः। नाम सः नियमः वार्तिककृता स्वयम् उक्तः वर्तते भोः। अस्माभिरेव तन्नोच्यते। द्विवचनपरकत्वे सति उभशब्दात् अयच प्रत्ययः न भवितुम् अर्हति। तथा नास्ति। तद् सः नियमः नास्ति इति नास्ति, सः नियमः अस्ति। वार्तिककृता स्वयम् उच्यते। कथयति द्विवचने सति अयच प्रत्ययो न इति द्विवचने सति अयच प्रत्ययः न भवति इति यत् अभिहितम् इति यद् उक्तम् अभिहितम् अर्थात् यद् उक्तं तद् उभयोन्यत्र इति वदता वार्तिककृता उक्तम् इत्यर्थः। उभयोन्यत्र इति वचनं कथयता इति वचनं वदता केन वार्तिककृता नाम वार्तिककारेण उक्तम् द्विवचने सति अयच प्रत्ययः न भवति इति। किमुक्तम् उभयोन्यत्र मूले उक्तम् अस्ति खलु उभयोन्यत्र। कथयति अग्रे व्याख्याता अन्यत्र इत्येतद् व्याचष्टे। नाम उभय
शब्दः उभयः अन्यत्र इति खलु वार्तिकस्य पदच्छेदः। तत्र अन्यत्र इत्यस्य कः अर्थः तद् व्याचष्टे, नाम तस्य व्याख्यां करोति। किम्? अन्यत्र द्विवचनपरत्वाभावे इति मूले पश्यन्तु। अन्यत्र द्विवचनपरत्वाभावे, अन्यत्र तत्र मूले भवन्तः स्पष्टतया अवगमनाय अन्यत्र एतदनन्तरम् इत्युक्ते अथवा अर्थात् इति योजयन्तु स्पष्टतार्थं। नाम उभयोन्यत्र इत्यस्मिन् वार्तिके तत्र अन्यत्र अर्थात् द्विवचनपरत्वाभावे, नाम द्विवचनपरत्वस्य अभावे सत्येव उभशब्दात् अयच प्रत्ययः भवति इति अर्थः। सम्यक्। अस्याः पङ्क्तेः इतोपि स्पष्टीकरणं कुर्वन् व्याख्याता कथयन्नस्ति। किं कथयति पश्यन्तु। उदाहृतवार्तिके अन्यत्र इत्यनेन द्विवचनात् अन्यस्मिन् परे इत्यर्थः विवक्षितः। द्विवचनात् अन्यस्मिन् परे इति अर्थः अपेक्षितः। उभशब्दात् अयच् प्रत्ययः तदा एव भवति यदा द्विवचनात् भिन्नः प्रत्ययः परतः भवति, तदा एव। यथा उभयतः, उभयत्र, अत्र उभशब्दात् तस् प्रत्ययः परतः वर्तते, तस्तु द्विवचनं न भवति। उभशब्दात् उभयत्र इत्यत्र च उभशब्दात् त्रल् प्रत्ययः परतः वर्तते, त्रल् तु द्विवचनं न भवति, अतः उभशब्दात् अयच् प्रत्ययः भवितुम् अर्हति। अत एव उभयशब्दस्य द्विवचनं न भवति इति वयम् अग्रे पठिष्यामः। उभया, उभया। एवं खलु, तदग्रे ज्ञास्यते। तदेव पुनः पश्यन्तु व्याख्यातारं किं कथयति। वार्तिके अन्यत्र इत्यनेन द्विवचनात् अन्यस्मिन् परे, नाम द्विवचनात् अन्यस्मिन् परे, नाम अन्यत्र इत्यस्य अयमर्थः ग्राह्यः, इत्यर्थः विवक्षितः, नाम एषः अर्थः विवक्षितः वर्तते। कथयति अग्रे। अन्याभावः द्विवचनटाविषयत्वात्, अन्य अभावः द्विवचनटाविषयत्वात् इति पूर्ववार्तिके द्विवचनस्य एव प्रस्तुतत्वादिति भावः। नाम तस्मात् पूर्वं तत्र वार्तिककारेण अन्यत् वार्तिकं पठ्यते। किम्? अन्याभावः द्विवचनटाविषयत्वात्, तस्मात् वार्तिकात् द्विवचनविषयस्य अत्र अनुवर्तनं भवति। क्व? उभयोन्यत्र। अतः अत्र एतादृशः अर्थः स्वीक्रियते। उभयोन्यत्र, अन्यत्र नाम द्विवचनपरत्वाभावे सति उभशब्दात् अयच भवति इति। एवं खलु। कथयति टाप् ग्रहणं तु तत्र अविवक्षितम् इति कैयटादिषु स्पष्टं। नाम द्विवचनटाप् विषयत्वात् इति पूर्ववार्तिके टाप् यद् वर्तते तस्य अनुवर्तनम् अत्र न भवति। क्व? उभयोन्यत्र, तन्न विवक्षितं, तदविवक्षितम् अस्ति। अन्याभावो द्विवचन टाप् विषयत्वात् इत्यस्मात् द्विवचनम् इत्येव अन्यत्र इत्यनेन विवक्षितं वर्तते इति कैयटादिषु स्पष्टम् इति तत्र कैयटेन स्पष्टीकृतः अस्ति विषयः। नाम अस्माकं विचारः सम्पन्नः वर्तते, अग्रिमः अतिरिक्तः विचारः किञ्चित् स्पष्टतार्थं कथयन् अस्ति व्याख्याता, तावदेव। तर्हि एतावता तेन किम् आयातं, किं लब्धं तदग्रे कथयति। ततश्च सर्वनामता निमित्तक अकजर्थः उभशब्दस्य सर्वादिषु पाठः इति स्थितम्। नाम सर्वनामसंज्ञां निमित्तीकृत्य प्रवर्तते यः अकच, तस्य अकचः कृते उभशब्दस्य पाठः सर्वादिषु शब्देषु कर्तव्यः एव इति सिद्धान्तः स्थितः भवति, अथवा इति सिद्धान्तः अस्माकं सविधे लब्धः वर्तते। सम्यक्। अग्रे कथयति। अत्र यद् वक्तव्यं
तत्तद्धितप्रक्रियायाम् उभादुदात्तो नित्यम् इत्यत्र वक्ष्यते। नाम इतोपि अत्र केचन विशेषाः वक्तव्याः सन्ति, तद् उभादुदात्तो नित्यम् इत्यत्र अस्माभिः विस्तरेण वक्ष्यते इति व्याख्यात्र उच्यते। सम्यक्। इति उभशब्दस्य पाठः अस्माभिः किमर्थः सर्वादिगणे कर्तव्यः इत्यस्मिन् विषये ज्ञातम्। अग्रिमे पाठे वयम् एतं विषयं पुनः एकवारं स्मृत्वा अग्रे गच्छामः। अग्रिमाणां सर्वादिगणे पठितानां शब्दानां विषये चर्चां करिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अस्माकं क्रमे क्षन्तव्यः अजन्तपुल्लिङ्गप्रकरणस्यास्य 31 पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।